वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। इदानीं भवतां पुरस्तात् परमलघुमञ्जूषायाम् अयं सप्तमः पाठः भवति। स्फोट स्वरूपं परादिवाक् स्वरूपं च तदधिकृत्य अध्यापयिष्यामि। तत्र ये मुख्यांशाः भवन्ति ते इत्थं सन्ति। स्फोट विषये मीमांसक मतमादौ अनुद्यते, अतः स्फोट विषये मीमांसक मतानुवादः, तत्खण्डनं, स्फोट विषये नैयायिक मतानुवादः, तन्मत निरासः, वैयाकरणनये स्फोट स्वरूपं परादिवाक् स्वरूपं च। इतः पूर्वं भवद्भिः वृत्तेः त्रयो भेदाः शक्ति लक्षणा व्यंजना रूपाः सप्रपंचम् अधीताः। तत्र शक्ति प्रकरणान्तर्गते स्फोट परिचयात्मके प्रथमे पाठे वृत्त्याश्रयः शब्दः इति कृत्वा ग्रंथकारेण आदौ स्फोटस्य स्थूलतः परिचयः कारितः। तदित्थं वर्णपदवाक्यभेदेन स्फोटस्त्रिधा, तत्रापि जातिव्यक्तिभेदेन पुनः षोडा, अखंड पदस्फोटः, अखंड वाक्यस्फोटश्चेति अष्टौ स्फोटाः सिद्ध्यन्ति। इतोपि विविच्य एवं वक्तुं शक्यते वर्णस्फोटः द्विविधः, वर्णजातिस्फोटः, वर्णव्यक्तिस्फोटश्च। पदस्फोटः त्रिविधः, पदजातिस्फोटः, सखंड पदव्यक्तिस्फोटः, अखंड पदव्यक्तिस्फोटश्च। वाक्यस्फोटोऽपि त्रिविधः, वाक्यजातिस्फोटः, सखंड वाक्यव्यक्तिस्फोटः, अखंड वाक्यव्यक्तिस्फोटश्च। येषु शाब्दिकानां मते वाक्यस्फोटस्य प्राधान्यं लोके वाक्यस्फोटस्यैव अर्थबोधकत्वात् तेनैव अर्थपरिसमाप्तेश्च। यतः लोके न वर्णः नापि पदं निराकांक्षरूपेण ज्ञानं जनयितुं समर्थं, वाक्यं हि व्यवहारे शक्तिग्रह साधनम् इति तस्मात् निराकांक्षरूपेण ज्ञानं जनयत्येव। एवञ्च वाक्यादेव निराकांक्षरूपेण ज्ञानं भवति। अनया रीत्या स्फोटस्य सामान्य परिचयः भवतां पूर्वमस्त्येव, स च पुनः स्मारितः। प्रकृतपाठे स्फोट विषये मीमांसक मतानुवादः, तत्खण्डनं, नैयायिक मतानुवादः, तत्खण्डनं, स्फोट स्वरूपं परा पश्यन्ति मध्यमा वैखरी इति परादिवाक् चतुष्टय स्वरूपं च अत्र क्रियते इति पूर्वम् उक्तम् अस्माभिः मुख्यांशत्वेन। तत्र आदौ मीमांसक मतानुवादः, मीमांसकाः स्फोटं स्वीकृत्य तदाश्रित्य किं कथयन्ति इति अत्र निरूप्यते। अत्र यो वृत्त्याश्रयः अष्टविधः स्फोटात्मकः शब्दः उच्यते, तत्र अष्टविधेषु कतमः वृत्त्याश्रयो भवति इति चेत् मीमांसकाः वर्णः इति वदन्ति। यद्यपि मीमांसकाः वर्णनित्यतावादिनः, तथापि वर्णानां नित्यताम् अंगीकुर्वन्तोपि न तस्य स्फोटरूपत्वम् अंगीकुर्वन्ति इति विशेष्य भवद्भिः ज्ञातव्यम्। ते वर्णानां प्रत्येकमर्थस्य वाचकत्वम् अंगीकुर्वन्ति। तेषां मते गौर् इत्यत्र गकार औकार विसर्जनीयाः शब्दः। वर्णाः एव समुदायभावापन्नाः पदव्यपदेशभाजः सन्तः अर्थानां वाचकाः भवन्ति। तेषामेव अर्थेन सह शक्तिरूपः सम्बन्धः इति। गौर् इत्यत्र वर्णाः एव शब्दः, न च स्फोटात्मकः शब्दः कश्चित्, वर्णत्रयातिरिक्तस्य स्फोटस्य बुद्ध्यविषयत्वात् इति तथा उक्तं तैः। मीमांसकमतखण्डनम् अस्माभिः इत्थं क्रियते, यथा ग्रन्थे उक्तं वर्णाः प्रत्येकमर्थवन्तः वृत्त्याश्रया इति मीमांसकोत्वं सम्यक् नास्ति। कुतः? तत्र इदं ज्ञातव्यमादौ वर्णानां प्रत्येकं वाचकत्वम् उत वर्णसङ्घातस्य इति निर्णयः कर्तव्यः। न हि वर्णानां प्रत्येकं वाचकत्वं सम्भवति, तथा च प्रथमेनैव बोधसम्भवात् द्वितीयादिवर्णोच्चारणमेव व्यर्थं स्यात्। यदि गौर् इत्यत्र गकारस्यैव वाचकत्वं, तदा औकारविसर्जनीयोच्चारणं व्यर्थमेव। किंच धनं वनम् इत्यादौ प्रत्येकमर्थवत्वे प्रतिवर्णं सुबुत्पत्ति नलोपादि प्रसंगश्च स्यादिति तत्तद्वर्णोच्चारणस्य तत्र व्यर्थता भवति। एवञ्च यतः वर्णः तत्र अर्थवान् इति तदाश्रित्य इदमुच्यते। अस्तु तर्हि वर्णसङ्घातस्य वाचकत्वम् इति चेत् तदपि न सम्भवति उच्चरित प्रध्वंसितत्वात्।
यतः उच्चारणकाल अव्यवहितोत्तरकाले एव प्रध्वंसिनां क्षणमात्रस्थायिनां वर्णानां संघात एव भवितुं नार्हति। संघातस्तु समकाल उपस्थितानामेव भवति यथोक्तं तार्किकैः। योग्य विभु विशेष गुणानां सोत्तरवर्ती योग्य विभु विशेष गुण नाश्यत्वेन एककालावच्छेदेन वर्ण समुदाय असंभवेन वर्ण संघातः दुर्लभः। एवंच वर्णानां योगपद्यासंभवेन समुदायस्य असंभवः। वर्ण विषये उत्पत्तिपक्षः अभिव्यक्तिपक्षश्च वर्तते। तत्र उभयपक्षेपि क्षणात्मककालावच्छिन्न एव वर्णः तदात्मक कालस्य यथा प्रत्यक्षत्वासंभवः तथैव तत्कालावच्छिन्न वर्णस्यापि क्षणात्मकत्वं सिद्ध्यति। एवं क्षणिकवादिभिस्तु उच्चारणकाले एव विनाशित्वम् उच्यते वर्णानाम्। अस्माभिरपि उच्चरित प्रध्वंसितत्वात् समुदायासंभव इति उच्यते। तथापि क्रियायाः क्रमिकत्वात् उच्चारण प्रध्वंसयोः योगपद्यासंभवः। यथा हि वर्णोच्चारणस्य यः अधिकरणकालः यस्मिन् काले वर्णः उच्चार्यते तस्माद् उत्तरकालः अव्यवहित अनन्तरवर्तिकालः तस्मिन् वर्तिध्वंसः नाम स्थितिनाशः तस्य प्रतियोगित्वमेव उच्चरित प्रध्वंसितत्वमिति। यतो हि वर्णाः उच्चारणकाल अव्यवहितोत्तरकाल विनाशिनः। एवंच एतादृश उत्पत्तिविनाशि वर्णानां समुदायस्य एककालावच्छेदेन कथमपि असंभवः तेन समुदायस्यापि वाचकता न संभवति इति कथनस्य अभिप्रायः। अनेन वर्णः यस्मिन् क्षणे उत्पद्यते तस्मिन्नेव क्षणे नश्यति इति वादोऽपि निरस्तः। अत्र च प्रमाणम् इको यणचीति सूत्रार्थ बोधाय व्यवस्थार्थं तदुक्तं तस्मिन्निति निर्दिष्टे पूर्वस्य इति सूत्रं तत्र उपतिष्ठते। तेन पूर्वत्वस्य अव्यवहितत्वस्य च उपस्थितिर्भवति। तेन इको यणचि इति अचिक्रियमाणं कार्यम् अव्यवहितपूर्वस्य भवति इति वाक्यार्थः सम्पद्यते। यदि वर्णानाम् उत्पत्तिक्षणे एव विनाशः स्यात् तर्हि नष्टस्य वर्णस्य प्रत्यक्षत्वाभावात् कश्च पूर्वः कश्च परः इत्यादि व्यवहार एव न स्यात्। तदभावे हि इको यणचि इत्यादि सूत्राणामेव अप्रवृत्तिः स्यात् तत्तद् सूत्रार्थ ज्ञानाभावात्। अनेन मीमांसकोक्तं वर्णः एव वाचकः इति मतं निरस्तम्। अधुना नैयायिकानां कः वादः नाम तेषां किं मतमस्ति स्फोटविषये इति निरूप्यते। तत्र नैयायिक मते त्रयः कल्पाः सम्भवन्ति। ते इत्थं वदन्ति। तत्र प्रथमः वर्णानाम् अनित्यत्वेपि येषां वर्णानाम् उच्चारणं श्रुतं तेषां वर्णानां संस्कारः तद्बुद्धौ संजायते येन पश्चाद्वर्ति वर्णानाम् उच्चारण कालेपि पूर्वोच्चारित वर्णाः गृहीताः भवन्ति अव्यवहितोत्तरत्व संबंधेन। एवं उत्तरोत्तर वर्णैः सह पूर्व वर्णानां गृहीतत्वेन पदं प्रत्यक्षतामायाति यतः शाब्दबोधः संभवति इति प्रथमः कल्पः। द्वितीये ते वदन्ति अथवा शब्दज शब्दन्यायेन वीचीतरंग न्यायेन वा चरमवर्ण प्रत्यक्ष पर्यन्तं पद प्रत्यक्षोपपत्तिः। अस्य अयम् अभिप्रायः यथा हि भेर्यादिभिः उत्पादितः कश्चित् शब्दः स्वविनाशात् पूर्वमेव शब्दान्तरम् उत्पादयति सजातीयं यथा वा उत्पन्ना वीचिः स्वप्रलयात् प्राग् विच्यन्तरम् उत्पादयति तथैव शब्दात् शब्दान्तरोत्पत्तिः इति न्यायेन पूर्व उच्चरित वर्णाः तावत्पर्यन्तं स्वसजातीयं ध्वनिम् उत्पादयन्ति यावत्पर्यन्तं श्रोता चरमवर्णं न शृणोति। इत्थं चरमवर्ण श्रवणकाल पर्यन्तं पूर्वोच्चरित वर्णानाम् उत्पद्यमानत्वात् समस्तं पदं प्रत्यक्षतायाः विषयः भवति। अधुना तृतीयः कल्पः कः इति पश्यामः तेषाम्। अथवा पूर्व वर्णानां नाम प्रागुच्चरित वर्णानां यः अनुभवः तज्जन्यः यः संस्कारः तस्य सहचरः यश्चरम वर्णः तस्य अनुभवात् पद प्रत्यक्षत्वं तेन च शाब्दबोधो जायते। अनया रीत्या नैयायिकाः त्रिविध कल्पैः वर्णानाम् अनित्यत्वेपि शाब्दबोधो जायते इति वदन्ति। अधुना कल्पत्रयेण नैयायिकैः यदुक्तं तत् अस्माभिः क्रमेण निरस्यते इत्थम्।
तत्र वर्णानित्यतावादिनः नैयायिकाः पदप्रत्यक्षता विषये यत् प्रतिपादयन्ति तत्सर्वम् अयुक्तम्। तत्र प्रथमे कल्पे अयं पूर्वः अयं परः इति व्यवहारः नोपपद्यते। तन्मते वर्णानाम् अनित्यत्वात् पूर्व वर्णस्य अभावात् तदुत्तरवर्णे नाम नष्ट विद्यमानयोर्मध्ये अव्यवहितोत्तरत्व संबंध एव उपपादयितुम् अशक्यः। अव्यवहितोत्तरत्व संबंधः तत्रैव संभवति यत्र एककालावच्छेदेन द्वयोः पदार्थयोः सद्भावः इति। द्वितीये कल्पे शब्दज शब्दन्यायेन यद्यपि पदप्रत्यक्षोपपादनं संभवति तथापि तत्पदं न विद्यमानम्। एवंच तस्मिन् शक्त्याश्रयतायाः ज्ञानस्य अनुपपत्तिः स्पष्टैव। यदि अविद्यमाने पदेपि वृत्त्याश्रयता स्वीक्रियते तदा नष्टः घटः जलवान् इत्याकारके ज्ञानस्यापि प्रमात्वं स्यात्। दृष्टान्तानुसारेण यया रीत्या नष्टे नाम अविद्यमाने घटे आधेयस्य जलस्य आश्रयता न सिद्ध्यति तथैव तयैव रीत्या अविद्यमाने पदे वाच्यार्थबोधकवृत्तेः आश्रयतायाः असंभव एव। तस्मात् द्वितीयः कल्पः अपि तेषां न समीचीनः। तृतीयः यः कल्पः वर्तते तत्र इत्थमुच्यते तृतीये तु अनुभवानुसारं संस्कारेऽपि क्रमः इति अनुभवविरुद्धम्। कुतः पूर्व वर्णजन्य संस्कार विशिष्ट चरमवर्णानुभवेन शाब्दबोधः इति मते वर्णक्रमेणैव संस्कारक्रमः इति विनिगमकाभावात् क्रमस्य विपरीतबोधेन ततः अनभिष्ठार्थोऽपि आपद्येत। नदी दीनः सरो रसः इत्यादौ यतः नदी इति पदं श्रुत्वा आदौ नकारः श्रुतः तदनन्तरं दकारः ततः इकारः इत्यादिकं तद् विपरीततयापि भवितुम् अर्हति। तत्र विनिगमकं किं नाम अनेनैव क्रमेण बोधः भवतु इति। तस्मात् तद् न स्वीक्रियते। किञ्च वर्णानाम् उत्पत्ति स्वीकारे तत्र भेदस्यापि अनिवार्यता स्यात्। अस्माकं मते वर्णाः नित्याः नाम शब्दः नित्यः अस्माकं तु तस्य उत्पत्तिरेव नास्ति। नैयायिकानां मते वर्णानाम् उत्पत्ति स्वीकारे तत्र भेदस्यापि अनिवार्यता अंगीकार्या। यतः उत्पत्तिमत्सु मनुष्येषु भेदः दृश्यते तथैव उत्पत्ति विनाशवदां वर्णानां समुदाय रूपस्यापि भेदः अंगीकरणीयः। तथा सति एकः इन्द्रशब्दः क्रतुशते प्रादुर्भूतः युगपत् सर्वयागेषु अंगं भवति इति भाष्यस्यापि विरोधः स्यात्। तत्र भाष्ये प्रादुर्भूतः इत्यस्य अभिव्यक्तः इत्यर्थः उक्तः न तु उत्पन्नः। तेन वर्णानाम् उत्पत्तिपक्षः यः नैयायिकैः आदृतः तन्मते भेदः अवश्यमभ्युपेयः स अस्माकं मते न संगच्छते अस्माकं नये शब्दानां नित्यत्वात्। अस्माकं तु भाष्यस्यैव परमप्रामाण्यमस्ति। अतः भाष्ये यथा उक्तं तद्वद् अस्माभिः अंगीक्रियते। किंच वर्णानाम् उत्पत्तिपक्षे शब्दनित्यता हान्या शब्दार्थसम्बन्धस्यैव हानिः स्याद् इत्यस्ति महान् दोषः। कुतः शब्दः नित्यः अर्थः नित्यः तयोः सम्बन्धश्च नित्यः इति सिद्धे शब्दार्थसम्बन्धे इत्यत्र उक्तम्। तस्मात् अनया रीत्या नैयायिकैः त्रिधा विकल्प्य पदप्रत्यक्षतां संसाध्य शाब्दबोधम् उत्पद्यते इत्युक्तं तत्सर्वं न संगच्छते अस्माकं मते इति निराक्रियते अस्माभिः। अतः परं स्फोटस्वरूपं किमिति कथयामः। पूर्वोक्तरीत्या वर्णवादीनां मीमांसकानां पदवादीनां नैयायिकानां वृत्त्याश्रय विषये मतं प्रत्याख्याय कस्तर्हि वृत्त्याश्रय शब्दः इति मूलपङ्क्तिः वर्तते। कस्तर्हि वृत्त्याश्रयः शब्दः इति जिज्ञासा शमनाय ग्रन्थकारः वदति स्फोटात्मको हि वृत्त्याश्रयः शब्दः स्फोटः अन्तर्नादः आत्मा स्वरूपं यस्य स स्फोटात्मकः इत्यर्थः। स च शब्द ब्रह्मस्वरूपः मध्यमानादः तस्य व्यञ्जकः इत्येतत् सर्वम् अस्मिन्नेव पाठे अग्रे निरूप्यते। एवं तर्हि कोऽयं स्फोटो नाम इति चेत् चतुर्धा हि वाक् वर्तते। यतोहि अस्माभिः मध्यमानादः तस्य व्यञ्जकः इत्युक्तम्। अतः वाक् इति प्रसङ्गातागतं वाक् स्वरूपमपि तत्र वर्णनीयं भवति। तस्मात् चतुर्धा हि वाक् वर्तते परा पश्यन्ति मध्यमा वैखरी च। तत्र परावाक् स्वरूपं किमस्ति इति प्रतिपादयामि। मूलाधारस्थ पवन संस्कारीभूता मूलाधारस्था
शब्द ब्रह्म रूप स्पंद शून्य बिंदु रूपिणी परावागुच्यते। मूलाधारो नाम मूल प्रकृत्यात्मिका कुंडलिनी अर्थात कुंडलिनी नाम षण्णवत्यंगुलः देहायामः तत्र अंगुलार्ध सहितं सप्तचत्वारिंशत् अंगुलात्मकम् अधः उपरि च परित्यज्य एकांगुली परिमितेन मध्ये मूलाधारः उच्यते। यथोक्तं पायवंगात् द्व्यंगुलादूर्ध्वं लिंगाच्च द्व्यंगुलादधः मध्यमेकांगुलं यच्च देह मध्यं प्रचक्षते। एवंच मूलाधारे कुंडलिन्यां स्थितः यः पवनः तत्संस्कारीभूता तेन पवनेन संस्कारीभूता नाम ज्ञातम् अर्थं विवक्षोः पुंसः इच्छया जातेन प्रयत्नेन योगः एव मूलाधारस्थ पवन संस्कारः इत्युच्यते। तत्र मूलाधारस्थः नाम गुदलिंगान्तरगत चतुर्दल चक्रगता अनादिनिधनाख्या शब्द ब्रह्म स्वरूप स्पंद शून्य नाम क्रिया शून्य। तत्र स्पंदः नास्ति। कुतः इत्युक्ते अग्रे वक्ष्यते पश्यन्त्यां स्पंद सामान्यं मध्यमायान्तु स्पंद विशेषः इति। तस्मात् अत्र स्पंद शून्य परा बिंदु रूपिणी वाग् अभिधीयते। परा हि अत्यंत सूक्ष्मत्वेन अग्राह्यत्वात् सूक्ष्मा इत्यपि कथ्यते। तदुक्तं स्वरूप ज्योतिरेवान्तः सूक्ष्मा वागनपायिनी इति अनया रीत्या परा वाचः स्वरूपमुक्तं। द्वितीया वाग् भवति पश्यन्ति। यदा सह वायुः नाम मूलाधारात् नाभि पर्यन्तमागत्य अभिहन्ति तदा वायुना अभिव्यक्ता मनोगोचरीभूता पश्यन्ति वागुच्यते। एषा तु लोकव्यवहारातीता मनसः विषया निरवयवा एव, किन्तु योगिनां तु तत्रापि प्रकृतिप्रत्ययविभागावगतिः अस्ति। अत्र हि पदार्थाः अवभासिता भवन्ति शब्दार्थाभिन्नत्वेन। पदार्थानां प्रकाशिका इत्येषा पश्यन्ति। एतद्वयं वाग्ब्रह्म योगिनां समाधौ निर्विकल्पक सविकल्पक ज्ञान विषये इत्युच्यते। अधुना मध्यमा स्वरूपमुच्यते। ततः नाम परा पश्यन्ति मध्यमा। ततः नाम नाभिपर्यन्तं यः वायुः आगत्य अभिहन्ति ततः उपरि। ततः हृदयपर्यन्तम् आगच्छता तेन वायुना अभिव्यक्ता तत्तदर्थवाचक शब्दस्फोट रूप श्रोत्र ग्रहणायोग्यत्वेन सूक्ष्मा जपादौ बुद्धिः निर्ग्राह्या मध्यमा वागुच्यते। एवंच मध्यमा वाक् सा भवति यत्र शब्दः विशिष्ट क्रममाश्रित्य बुद्धौ प्रत्यवभासते। एषैव स्फोटात्मिका स्फोट व्यंजिका च। एषापि परश्रोत्र ग्रहणायोग्यत्वेन सूक्ष्मा अत्रैव बुद्धिः अर्थस्य कृते शब्दनिश्चयं करोति। एवं वैखरी वाक् चतुर्थी। ततः हृद्देशात् आस्य पर्यन्तम् आगच्छता तेन वायुना ऊर्ध्वम् आक्रामता च मूर्धानमाहत्य परावृत्य च तत्तस्थानेष्वभिव्यक्ता परश्रोत्रेण ग्राह्या वैखरी वाक् उच्यते। एवंच कंठदेशगा वैखरी इति। एषा व्यक्त वर्ण समुच्चारण प्रसिद्ध साधुभाव भ्रष्ट संस्काराच्चापि उक्ता अपरिमित भेदाच। एषा परश्रोत्र ग्राह्या वाग्व्यवहार साधन भूता भवति। एताः चतस्रः वाचः अनया कारिकया एवं सस्वरूपं संग्रहीताः सन्ति। यथा परा वाङ्मूल चक्रस्था पश्यन्ति नाभिसंस्थिता हृदिस्था मध्यमा ज्ञेया वैखरी कंठदेशगा। वैखर्या हि कृतो नादः परश्रवणगोचरः मध्यमया कृतो नादः स्फोट व्यंजक उच्यते। एवंच अनया कारिकया चतस्रूणामपि वाचां स्वरूपं संक्षेपतः उक्तं यत् यदा पवनः तत्तस्थानम् अभिहन्ति तदा तत्तस्थाने अभिव्यक्तः पवनः तत्तन्नाम्ना व्यवह्रियते। तदित्थं मूलचक्रस्था परा भवति। पश्यन्ति नाभिप्रदेशमागता मध्यमा हृत्प्रदेशं प्राप्ता वैखरी कंठप्रदेशम् अभिहत्य परश्रवणगोचरा वाग्व्यवहार रूपा भवति। तदेव उक्तं ऋग्वेदेऽपि चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहा त्रीणि निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति। तत्र चतस्रस्वपि स्फोटव्यञ्जिका मध्यमा एव। स्फोटरूप शब्दस्य व्यञ्जकस्तु मध्यमानादः
वैखरीनादस्तु मध्यमानादस्य परश्रोत्रग्राहकः तस्मात् वैखरी वाग्व्यवहाररूप परश्रवणगोचरा इति कथ्यते। अत्र अयं विशेषः जागरूकतया श्रोतव्यं। युगपदेव मध्यमा वैखरीभ्यां नादः नाम ध्वनिः उत्पद्यते। तत्र मध्यमानादः अर्थवाचकः स्फोटात्मकशब्दव्यञ्जकः, वैखरीनादो नाम ध्वनिः शब्दः सकलजनश्रोत्रग्राह्यः भेर्यादिनादवत् निरर्थकः। मध्यमानादस्तु वैखरीकृत नादापेक्षया सूक्ष्मः अतएव सूक्ष्मतर इति उक्तिः। कर्णपिधाने जपादौ च सूक्ष्मतर वायुव्यङ्ग्यः शब्दब्रह्मरूप स्फोटव्यञ्जकश्च। शब्दब्रह्मरूपस्फोटव्यञ्जकः इत्यस्य अयमर्थः शब्दब्रह्मरूपो हि स्फोटः स्फुट्यते अभिव्यज्यते वर्णैः इति स्फोटः अर्थः तस्य इति, अथवा स्फुटति अर्थः अस्मादिति स्फोटः शब्दः इति शब्दार्थ परतया अस्माभिः व्याख्यातम्। तस्य च मध्यमानादः व्यञ्जकः प्रकाशकः इति यावत्। तादृश मध्यमानादव्यङ्ग्यः शब्दः स्फोटात्मकः ब्रह्मरूपः नित्यश्च। मध्यमानादेन व्यङ्ग्यः प्रकाश्यः स्फोटात्मकः। शब्दः इति कथनेन मीमांसकोक्तः वर्णवादः निरस्तः। ब्रह्मरूपो नित्यश्च इति कथनेन नैयायिकानाम् अनित्यतावादिनः तेषाम् अनित्यत्ववादः अपि निरस्तः। अनया रीत्या अस्मिन् पाठे अस्माभिः शब्दब्रह्मण स्वरूपम् अनन्तरं स्फोटविषये मीमांसकमतम् इत्येतत् सर्वम् उक्तं। यद्यदुक्तं तस्य सर्वस्यापि अधुना भवतां पुरतः सारतया सर्वं कथ्यते। तत्र आदौ स्फोटः अष्टविधः इति शक्ति प्रकरणस्थं संस्मार्य कोऽसौ वृत्त्याश्रयः शब्दः इति जिज्ञासायां ग्रन्थकारोक्तदिशा प्रथमतया मीमांसकानां मतमुपन्यस्तं। मीमांसकाः यद्यपि वर्णनित्यतावादिनः तथापि वर्णानामेव वाचकत्वम् उरीकुर्वन्ति। तेन गौरित्यत्र गकारः औकारः विसर्जनीय इति, एवञ्च गकार औकार विसर्जनीया एव प्रत्येकं वाचकाः इति तेषां मतम्। ते शब्दस्य नित्यताम् अङ्गीकुर्वाणापि तस्य स्फोटस्वरूपत्वं तु न अङ्गीकुर्वन्ति इति वैलक्षण्यं। यदि तन्मतरीत्या वर्णाः प्रत्येकं वाचकाश्चेत् द्वितीयादिवर्णोच्चारण व्यर्थतापत्तिः। यदि च वर्णसङ्गातः वाचकः तदापि उच्चरित प्रध्वंसितत्वेन वर्णानां योगपद्या सम्भवात् तदपि अयुक्तम् इति अस्माभिः विस्तरेण प्रतिपादितम्। अग्रे च क्षणवादिमते वर्णानाम् उत्पत्तिपक्षे अभिव्यक्तिपक्षे वा तेषां क्षणमात्रस्थायित्वात् अग्रिमक्षणे तेषाम् अभावात् तेषां वाचकत्वं न सम्भवति। सतः एव शब्दस्य प्रत्यक्षत्वात् इत्यादि रीत्या मीमांसकमतं क्षणिकवादीनां मतं च निरस्तम्। ततः पदप्रत्यक्षता विषये नैयायिकमतानुसारि कल्पत्रयम् अनुद्य निराकृतम् अस्माभिः। तथा हि वर्णानाम् अनित्यत्वेपि उत्तरोत्तरवर्णे पूर्वपूर्ववर्णस्य संस्कारवशात् अव्यवहितोत्तरत्व सम्बन्धेन पदप्रत्यक्षत्वम् इति प्रथमः कल्पः। यद्वा शब्दन्यायेन पूर्वपूर्वजाः वर्णाः चरमवर्णपर्यन्तं जायमानाः एव तेन पदप्रत्यक्षत्वम् इति द्वितीयः कल्पः। यद्वा पूर्ववर्णानुभवजन्य संस्कार सहचर चरमवर्णानुभवात् शाब्दबोधः इति तृतीयः कल्पः। एते त्रयोऽपि कल्पाः क्रमेण निराकृताः ग्रन्थकारेण। प्रथमे अयं पूर्वः अयं परः इत्यादि व्यवहारः अशक्यः नष्टविद्यमानयोः अव्यवहितोत्तरत्व सम्बन्धस्य अभावात्। द्वितीये तु शब्दन्यायेन पदप्रत्यक्षता उपपादनेऽपि पदस्य अविद्यमानतया शक्त्याश्रयत्वस्य ग्रहानुपत्तिः तेन ज्ञानं न जायते। तृतीये येन क्रमेण अनुभवः तेनैव क्रमेण बोधोऽपि स्यात् इत्यत्र विनिगमकं किमपि नास्ति। तस्मात् सरोरसः नदीदीनः इत्यादि विपरीत क्रमेणापि बोधः स्यात्। एवञ्च नैयायिकमते दोषान् प्रदर्श्य कस्तर्हि वृत्त्याश्रयः शब्दः इति प्रश्ने समाधात् ग्रन्थकारः शब्दब्रह्मरूपः नित्यः स्फोटात्मकः शब्दः इति तत् प्रतिपादयितुं परापश्यन्ति मध्यमा वैखरी इति वाक्चतुष्टय स्वरूपं प्रदर्शितं। तत्र वैखरी पर श्रवणगोचरा मध्यमा तु सूक्ष्मतरा तया कृतः नादः एव स्फोटव्यञ्जकः इति विस्तरेण अस्माभिः प्रतिपादितम्। एकया कारिकया च परादिवाक् स्वरूपं संग्रहितं तदित्थं तत्र वर्णयामि पुनः। परावाङ्मूलचक्रस्था
ಪಶ್ಯಂತಿ ನಾಭಿಸಂಸ್ಥಿತಾ ಹೃದಿಸ್ಥಾ ಮಧ್ಯಮಾಜ್ಞೇಯ ವೈಖರಿ ಕಂಠದೇಶಗಾ ವೈಖರ್ಯಾ ಹಿ ಕೃತಃ ನಾದಃ ಪರಶ್ರವಣಗೋಚರಃ ಮಧ್ಯಮಯಾ ಕೃತೋ ನಾದ ಸ್ಫೋಟ ವ್ಯಂಜಕ ಉಚ್ಯತೆ ಇತ್ಯನಯಾ ರೀತ್ಯ ಸಮಾಪ್ತೋಯಂ ಪಾಠ ಶುಭಮಸ್ತು.